अथ श्री उच्छिष्टगणपतिस्तवराजे स्तोत्रम्। श्रीगणेशाय नमः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं। नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रीणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रम् शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचां मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्या मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या
समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रीणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं स निमित्तमाद्यं पदं त्रैलोक्या मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात्
इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रीणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्या मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः
स्थाणुः परं रूपमसौ सपायात्। इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्या मददस्तु तेनां
सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रेयुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचां मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ति वाचां निमित्तं स निमित्तमाद्यं
पदं त्रैलोक्या मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदा तं विश्वेश्वरं वाग्भिरभिष्टुवन्ति
वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यामददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात्। इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन युक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये। वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये। भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः। लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशु करेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं
विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्यामददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः
विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्यामददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। देव्युवाच पूजान्ते ह्यनया स्तुत्या स्तुवेत गणनायकं नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्यं सुकृतैकगम्यं स्तम्भैरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डस्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजूटतटे सदैव भागीरथीं तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेसौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हीरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये
वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्या मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं स विदारयेन्नः। श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणेशस्तवराजस्तोत्रम् श्रीगणेशार्पणमस्तु। ॐ गं गणपतये नमः।